ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिर्हरिदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवृत्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्ते सन् प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सनिमन्तर्धभ्रजदम्भुषुस्वयूर्णुभर्जमिसनामित्यस्य सूत्रस्य मध्ये भृञ इति धातुः यः पठितः तस्य इटः पक्षे बिभरिषति इत्यादीनि उदाहरणानि साधितानि। ततः अग्रिमः ज्ञपि इति धातुः तत्र पठितः। तद्विषये उक्तं यज्ञपिः पुगन्तः मित्संज्ञकः पकारान्तश्चौरादिकश्च इति। ततः उक्तम् इडभावे इको झलिति कित्वान् न गुणः अज्झनगमां सनि इति दीर्घः परत्वात् इणलोपेन बाध्यते इत्युक्तम्। आज्ञप्लहमित्यनेन ईत् अभ्यासलोपे च सति ज्ञीप्सति इति अनिटः पक्षे, इटः पक्षे तु जिज्ञपयिषति इति च रूपं तत्र अस्माभिः साधितम्। अत्र सर्वेषु लकारेषु रूपाणि उक्तानि च। यस्तु अमित् नास्ति धातुः तत्र तु ह्रस्वो न भवति, अतः ज्ञापि इति भवति। अतः तत्र जिज्ञापयिषति इत्यादीनि रूपाणि भवन्ति, तानि च रूपाणि अस्माभिः उक्तानि। ततः तत्र सन् इति धातुः सूत्रयः अन्तिमः तत्र उक्तं जनसनकन इत्यनेन आत्वं भवति, तच्च विकल्पेन भवति। आत्वपक्षे अनिटः पक्षे सिशासति इत्यादीनि रूपाणि साधितानि। किञ्च इटः पक्षे आत्वन्न भवति निमित्ताभावात् सिसनिषति इत्यादीनि च रूपाणि साधितानि। ततः तत्र विकल्पेन इडविधानाय वार्तिकम् एकम् आरब्धं। तनिपतिदरिद्रादिभ्यः सनो वा इड्वाचः इति। ततः तम् इति धातोः परतः सन् प्रत्यये सति अस्माभिः इडभावपक्षे तत्र विमर्शः क्रियमाणः अस्ति। तत्र तनोतेर्विभाषा इति सूत्रेण अस्य उपधायाः दीर्घः वा स्यात् झलादौ सनि इति विशिष्टा काचित् व्यवस्था च पठ्यमाना अस्ति। इदं सूत्रम् अस्य सूत्रस्य अर्थः च दृष्टः, उदाहरणानि तु इदानीं द्रष्टव्यानि वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सिसनिषति अत्र जनसन इत्यात्वं तु न सनो झलादित्वाभावात् स्तौतिर्ण्योरेविति नियमान् नश इति भावः तनिपति इति प्राप्तविभाषेयं। तनोतेर्विभाषा उपधाया दीर्घ इति नोपधायाः इत्यतः ढ्रलोपे पूर्वस्य दीर्घोणः इत्यतश्च तदनुवृत्तेरिति भावः। झलादौ सनीति अज्झन इत्यतस्तदनुवृत्तेरिति तदनुवर्तते। तत्र झलादाविति भाष्ये स्थितमिति भावः इति एतावत्पर्यन्तः व्याख्याभागः अपि पठितः। अयम् अस्मत्क्रमे सन् प्रकरणस्य अस्य तत्र 11 पाठः गतपाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे सन् प्रकरणस्य अस्य 12 पाठः तत्र आरब्धो भवति। अत्र तदेव नाम तन् धातोः सनि इडभावपक्षे नाम
तनिपतिदरिद्रादिभ्यः सनो वा इड्वाच्यः इत्यनेन इडभावपक्षे तनोतेर्विभाषा इत्यनेन च झलादौ सनि उपधायाः दीर्घभावपक्षे च तितानस तितांस इति धातुः सिद्धः भवति। अस्य धातोः रूपाणि अस्माभिः वक्तव्यानि वर्तन्ते। तत्र लटि परस्मैपदपक्षे यतोहि अयं धातुः उभयपदी इति कृत्वा उभयथापि रूपाणि सन्नन्तादपि भविष्यन्ति पूर्ववत्सनः इति नियमं पुरस्कृत्य। तितांसति तितांसतः तितांसन्ति तितांससि तितांसथः तितांसथ तितांसामि तितांसावः तितांसामः। ततः आत्मनेपदपक्षे तितांसते तितांसेते तितांसन्ते तितांससे तितांसेते तितांसद्वे तितांसे तितांसावहे तितांसामहे। लिटि परस्मैपदपक्षे तितांसाञ्चकार तितांसाञ्चक्रतुः तितांसाञ्चक्रतुः तितांसाञ्चक्रुः तितांसां चकर्थ तितांसाञ्चक्रतुः तितांसाञ्चक्र तितांसाञ्चकार तितांसाञ्चकर तितांसाञ्चकृप तितांसाञ्चकृम। भुविलिटि तितांसां बभूव तितांसां बभूवतुः तितांसां बभूवुः तितांसां बभूविध तितांसां बभूवथुः तितांसां बभूव तितांसां बभूव तितांसां बभूविव तितांसां बभूविम। असिलिटि तितांसामास तितांसामासतुः तितांसामासुः तितांसामासिथ तितांसामासतुः तितांसामास तितांसामास तितांसामासिव तितांसामासिम। लुटि परस्मैपदपक्षे तितांसिता तितांसितारो तितांसितारः तितांसितासि तितांसितास्थः तितांसितास्था तितांसितास्मि तितांसितास्वः तितांसितास्मः। आत्मनेपदपक्षे तितांसितासे तितांसितासाथे तितांसिताद्वे तितांसिताहे तितांसितास्वहे तितांसितास्महे। नैव मूल्य मध्यपुरुषे तितांसितासे तितांसितास्वहे तितांसितास् पुनः वदामि तितांसिता तितांसितारो तितांसितारः तितांसितासे तितांसितासाथे तितांसिताद्वे तितांसिताहे तितांसितास्वहे तितांसितास्महे। लृटि परस्मैपदपक्षे तितांसिष्यति तितांसिष्यतः तितांसिष्यन्ति तितांसिष्यसि तितांसिष्यथः तितांसिष्यथ तितांसिष्यामि तितांसिष्यावः तितांसिष्यामः। आत्मनेपदपक्षे तितांसिष्यते तितांसिष्येते तितांसिष्यन्ते तितांसिष्यसे तितांसिष्येथे तितांसिष्यद्वे तितांसिष्ये तितांसिष्यावहे तितांसिष्यामहे। लोटि परस्मैपदपक्षे तितांसतु तितांसतात तितांसतां तितांसन्तु तितांसतात तितांसतं तितांसत तितांसानि तितांसाव तितांसाम। आत्मनेपदपक्षे तितांसतां तितांसेतां तितांसन्तां तितांसस्व तितांसेथां तितांसध्वं तितांसयि तितांसावहै तितांसामहै। लङि परस्मैपदपक्षे अतितांसत् अतितांसताम् अतितांसन् अतितांसः अतितांसतम् अतितांसत अतितांसम् अतितांसाव अतितांसाम। आत्मनेपदपक्षे अतितांसत अतितांसेताम् अतितांसन्त अतितांसथाः अतितांसेथाम् अतितांसध्वम् अतितांसे अतितांसावहि अतितांसामहि। विधिलिङि परस्मैपदपक्षे तितांसेत् तितांसेतां तितांसेयुः तितांसेः तितांसेतं तितांसेत तितांसेयं तितांसेव तितांसेम। आत्मनेपदपक्षे तितांसेता तितांसेयातां तितांसेरन् तितांसेथाः तितांसेयाथां तितांसेध्वं तितांसेय तितांसेवहि तितांसेमहि। ततः आशीलिङि परस्मैपदपक्षे तितांस्यात् तितांस्यास्तां तितांस्यासुः तितांस्याः तितांस्यास्तं तितांस्यास्ता तितांस्यासं तितांस्यास्व तितांस्यास्म। आत्मनेपदपक्षे तितांसिशीष्ट तितांसिशीयास्तां तितांसिशीरन् तितांसिशीष्ठाः तितांसिशीयास्थां तितांसिशीध्वं तितांसिशीय तितांसिशीवहि तितांसिशीमहि।
लुङि परस्मैपदपक्षे अतितांसीत् अतितांसिष्टाम् अतितांसिषुः अतितांसीः अतितांसिष्टम् अतितांसिष्टा अतितांसिषम् अतितांसिष्व अतितांसिष्म आत्मनेपदपक्षे अतितांसिष्टा अतितांसिषाताम् अतितांसिषता अतितांसिष्ठाः अतितांसिषाथाम् अतितांसिष्ध्वम् अतितांसिषि अतितांसिष्वहि अतितांसिष्महि लृङि परस्मैपदपक्षे अतितांसिष्यत् अतितांसिष्यताम् अतितांसिष्यन् अतितांसिष्यः अतितांसिष्यतम् अतितांसिष्यता अतितांसिष्यन् अतितांसिष्याव अतितांसिष्याम आत्मनेपदपक्षे अतितांसिष्यता अतितांसिष्येताम् अतितांसिष्यन्त अतितांसिष्यथाः अतितांसिष्येथाम् अतितांसिष्यध्वम् अतितांसिष्ये अतितांसिष्यावहि अतितांसिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। ततः तत्र आत्वं यस्मिन् पक्षे न भवति तस्मिन् पक्षे अपि रूपाणि भवन्ति खलु, अनिट् पक्षे एव, नाम तनोदैर्विभाषा इत्युक्तं खलु। अतः आत्वभावपक्षे तितंसति इति तत्र लटि परस्मैपदपक्षे तितंसति तितंसतः तितंसन्ति तितंससि तितंसतः तितंसतः तितंसामि तितंसावः तितंसामः। ततः आत्मनेपदपक्षे तितंसते तितंसेते तितंसन्ते तितंससे तितंसेथे तितंसद्वे तितंसे तितंसावहे तितंसामहे लिटि परस्मैपदपक्षे तितंसाञ्चकार तितंसाञ्चक्रतुः तितंसाञ्चक्रुः तितंसाञ्चकर्थ तितंसाञ्चक्रतुः तितंसाञ्चक्र तितंसाञ्चकार तितंसाञ्चकर तितंसाञ्चकृव तितंसाञ्चकृम बहुलिटि तितंसां बभूव तितंसां बभूवतुः तितंसां बभूवुः तितंसां बभूविथ तितंसां बभूवथुः तितंसां बभूव तितंसां बभूव तितंसां बभूविव तितंसां बभूविम असिलिटि तितंसामास तितंसामासतुः तितंसामासुः तितंसामासिथ तितंसामासथुः तितंसामास तितंसामास तितंसामासिव तितंसामासिम आत्मनेपदपक्षे तितंसाञ्चक्रे तितंसाञ्चक्राते तितंसाञ्चक्रिरे तितंसाञ्चक्रिषे तितंसाञ्चक्राथे तितंसाञ्चक्रिड्वे तितंसाञ्चक्रे तितंसाञ्चकृवहे तितंसाञ्चक्रिमहे लुटि परस्मैपदपक्षे तितंसिता तितंसितारौ तितंसितारः तितंसितासि तितंसितास्तः तितंसितास्था तितंसितास्मे तितंसितास्वः तितंसितास्मः आत्मनेपदपक्षे तितंसितासे तितंसिता तितंसितारौ तितंसितारः तितंसितासे तितंसितासाथे तितंसिताद्वे तितंसिताहे तितंसितास्वहे तितंसितास्महे लृटि परस्मैपदपक्षे तितंसिष्यति तितंसिष्यतः तितंसिष्यन्ति तितंसिष्यसि तितंसिष्यथः तितंसिष्यथा तितंसिष्यामि तितंसिष्यावः तितंसिष्यामः आत्मनेपदपक्षे तितंसिष्यते तितंसिष्येते तितंसिष्यन्ते तितंसिष्यसे तितंसिष्येथे तितंसिष्यध्वे तितंसिष्ये तितंसिष्यावहे तितंसिष्यामहे लोटि परस्मैपदपक्षे तितांसतु तितांसता क्षन्तव्य तितंसतु तितंसता तितंसतां तितंसतां तितंसन्तु तितंस तितंसता तितंसतं तितंसत तितंसानि तितंसाव तितंसाम आत्मनेपदपक्षे तितंसतं कथम् आम् तितंसतां तितंसेतां तितंसन्तां तितंसस्व तितंसेतां तितंसध्वं तितंसै तितंसावहै तितंसामहै लङि परस्मैपदपक्षे अतितंसत् अतितंसताम् अतितंसन् अतितंसः अतितंसतम् अतितंसतः अतितंसम् अतितंसाव अतितंसाम आत्मनेपदपक्षे अतितंसत् अतितंसता अतितंसेताम् अतितंसन्त अतितंसथाः अतितंसेथाम् अतितंसध्वम् अतितंसे अतितंसावहि अतितंसामहि विधिलिङ्गि परस्मैपदपक्षे तत्र तितंसेत् तितंसेतां तितंसेयुः तितंसेः तितंसेतं तितंसेत तितंसेयं तितंसेव तितंसेन आत्मनेपदपक्षे तितंसेता तितंसेयातां तितंसेरन् तितंसेथाः तितंसेयाथां तितंसेध्वं तितंसेया तितंसेवहि तितंसेमहि आशीर्लिङ्गे परस्मैपदपक्षे तितंस्यात् तितंस्यास्तां तितंस्यासुः तितंस्याः तितंस्यास्तं तितंस्यास्ता
तितन्स्यासं तितन्स्यास्व तितन्स्यास्म आत्मनेपदपक्षे तितन्सिशीष्ट आत्मनेपदपक्षे तितन्सिशीष्ट तितन्सिशीयास्तां तितन्सिशीरन् तितन्सिशीष्ठाः तितन्सिशीयास्तां तितन्सिषीड्वं तितन्सिषीय तितन्सिषीवहि तितन्सिषीमहि। ततः लुङः परस्मैपदपक्षे अतितन्सीत् अतितन्सिष्ठाम् अतितन्सिषुः अतितन्सीः अतितन्सिष्टम् अतितन्सिष्टा अतितन्सिषम् अतितन्सिषम् अतितन्सिष्व अतितन्सिष्म आत्मनेपदपक्षे अतितन्सिष्टा अतितन्सिषाताम् अतितन्सिषत अतितन्सिष्ठाः अतितन्सिषाथाम् अतितन्सिध्वम् अतितन्सिषि अतितन्सिष्वहि अतितन्सिष्महि। लृङि परस्मैपदपक्षे अतितन्सिष्यत् अतितन्सिष्यताम् अतितन्सिष्यन् अतितन्सिष्यः अतितन्सिष्यतम् अतितन्सिष्यत अतितन्सिष्यम् अतितन्सिष्याव अतितन्सिष्याम आत्मनेपदपक्षे अतितन्सिष्यता अतितन्सिष्येताम् अतितन्सिष्यन्त अतितन्सिष्यथाः अतितन्सिष्येथाम् अतितन्सिष्यध्वम् अतितन्सिष्ये अतितन्सिष्यावहि अतितन्सिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे वार्तिकम् एकं पठ्यते। आशङ्कायामिति व्याख्याता इङ्गितं करोति। ततः मूले उच्यते आशङ्कायां सन्वक्तव्यः। कोऽर्थः व्याख्याता कथयति। आशंका विषयक क्रियावृत्तेः धातोः स्वार्थे सन्नित्यर्थः। एवं खलु इति कश्चन विशेषः अत्र वर्तते। यद्यपि तत्र वार्तिके तावत् तनि इति धातोः रूपाणि अस्माभिः दृष्टानि, नाम तनुविस्तारे इत्यस्य पतिदरिद्रा इत्यनयोः द्वयोः तु विषये रूपाणि अग्रे द्रष्टव्यानि वर्तन्ते। तत्र एकमुदाहरणम् उक्त्वा मध्ये आशङ्कायां सन्वक्तव्यः इत्येतस्य तत्र कथनस्य स्वारस्यं किं तद् अनुपदमेव अग्रे पतधातोः पिपतिषति इति कूलं पिपतिषति इत्येतस्य प्रतिपादनसमये स्पष्टता भविष्यति। अस्तु, सद्यः तत्र उदाहरणमेकं प्रस्तूयते। तत्र श्वाममूर्षति इति, एवं खलु। अपि च तत्र अयं सन् नाम आशङ्कायां सन् वक्तव्यं, नाम अयं सन् स्वार्थिकः यः सन् अस्ति सः कदा आशङ्काविषयकक्रियावृत्तेः धातुः, नाम धातुः तत्र आशङ्काविषयः यदि गम्यमानः भवति तदा क्रियावृत्त्यापन्न धातुः यः वर्तते, क्रिया नाम तादृश आशङ्काविषयकक्रियावृत्त्यापन्नधातुः यः वर्तते तस्मात् यः सन् सः तदेव धातोः कर्मणः कर्तृकादिच्छाया वा इत्येतस्मिन् अर्थे न, परन्तु स्वार्थे एव भवति। स्वार्थः तत्र शङ्कोपेतः भवति, नाम शङ्कया उपेतः, शङ्कया सहितः भवति। अतः तादृशे अर्थे तत्र सन् प्रत्ययः भवति इति भावः। किमुदाहरणं श्वामूर्षतीति, एवं खलु। तत्र मृङ् प्राणत्यागे इति धातुः भवति, वा न वा? अयं धातुः पूर्वं पठितः अस्ति अस्माभिः। तत्रापि
तुदादिगणे अयं धातुः पठितः। म्रियते म्रियेते म्रियन्ते इत्यादीनि रूपाणि तत्र साधितानि आसन्। एवं खलु। तर्हि तत्र श्वामुमूर्षति इति नाम इति यः प्रयोगः साध्यमानः वर्तते तस्य अर्थः श्वामरणं मर्तुम् इच्छति, मरणं कर्तुम् इच्छति इति अर्थः नास्ति। कोऽपि मरणम् इच्छति वा? सति क्लेशे इच्छत्यपि, नाम तथा जीवने कष्टम् अनुभवति, अस्तु एतदपेक्षया मरणमेव परं भोः इति, एवं किल। अतः परन्तु अत्र तथा नास्ति। अत्र तु शङ्का नाम आशङ्का क्रियते, नाम शुनकस्य तथा स्थितिः जाता वर्तते, तथा अस्य स्थितिर्दृश्यते यत् अयं कदाचित् मरणं प्राप्नुयात्, नाम न जीवेत्, तथा रोगापन्नः वर्तते, एवं खलु। अतः आशङ्का अत्र वर्तते। अत्र मर्तुमिच्छति इति विषयः इति अर्थः कर्तुं न शक्यते। परन्तु शङ्कितमरणो भवति इत्यर्थः। शङ्कितं मरणं यस्य, आम् अस्य मरणं भवितुमर्हति इति सम्यक् मुमूर्षति इति अस्ति। तर्हि मृङ् धातोः सन् भवति, आशङ्कायां सन् वक्तव्यः। अध्यनगमांसने इत्यनेन दीर्घः भवति। मृ स उदोष्टपूर्वस्य इत्यनेन उदादेशः भवति। रवरसन् मुर्स मुर्मुर्स मुमुर्स हलिच इत्यनेन दीर्घः। मुमूर्ष षत्वं मुमूर्ष इति धातुः जायते। अयं धातुः आत्मनेपदी भवति, अतः रूपाणि तत्र यद्यपि मुमूर्षति इति मूले रूपं दत्तमस्ति, यद्यपि अत्रत्या विशिष्टा व्यवस्था अग्रे अस्माभिः पठिष्यते। नाम अत्र म्रियतेर्लुङ्लिङोश्च इति लुङि लिङि च आत्मनेपदत्वं भवति, अन्यत्र तु शेषात्कर्तृपरस्मैपदत्वम् इदं नाम तत्र परस्मैपदत्वमेव भवति, एवं किल। न इदं सूत्रं पूर्वं पठितमस्ति अस्माभिः। तदेव लुङ्लिङोः शितश्च प्रकृतिभूतात् मृङः तङ् भवति नान्यत्र इत्युक्तम्, एवं खलु। नाम नियमार्थम् अस्ति तत् सूत्रम्। अनुदात्तङ् इदात्मनेपदम् इत्यनेनैव सिद्धे पुनः म्रियतेर्लुङ्लिङोश्चेति कुतः इति चेत्, नाम लुङि अपि च लिङि एव तत्र आत्मनेपदत्वं भवति, अन्यत्र तु शेषात्कर्तृपरस्मैपदम् इत्यनेन परस्मैपदत्वम् एव भवति इति तत्र उच्यते, एवं किल। तर्हि तद् निमित्तानि सम्यक्तया अत्र बुद्धौ स्थापनीयानि। लुङ्लिङोः शितश्च प्रकृतिभूतात् इति खलु उक्तम्, इत्यपि विशेषः अस्ति। आं तर्हि तत्र लटि मुमूर्षति मुमूर्षतः मुमूर्षन्ति मुमूर्षसि मुमूर्षत्थः मुमूर्षथ मुमूर्षामि मुमूर्षावः मुमूर्षामः। लिटि मुमूर्षाञ्चकार मुमूर्षाञ्चक्रतुः मुमूर्षाञ्चक्रुः मुमूर्षाञ्चकर्थ मुमूर्षाञ्चक्रतुः मुमूर्षाञ्चक्र मुमूर्षाञ्चकार मुमूर्षाञ्चकृव मुमूर्षाञ्चकृम। भुविलिटि मुमूर्षां बभूव मुमूर्षां बभूवतुः मुमूर्षां बभूवुः मुमूर्षां बभूविध मुमूर्षां बभूवथुः मुमूर्षां बभूव मुमूर्षां बभूव मुमूर्षां बभूविव मुमूर्षां बभूविम। असिलिटि मुमूर्षामास मुमूर्षामासतुः मुमूर्षामासुः मुमूर्षामासिथ मुमूर्षामासथुः मुमूर्षामास मुमूर्षामास मुमूर्षामासिव मुमूर्षामासिम। लुटि मुमूर्षिता मुमूर्षितारौ मुमूर्षितारः मुमूर्षितासि मुमूर्षितास्तः मुमूर्षितास्थ मुमूर्षितास्मि मुमूर्षितास्वः मुमूर्षितास्मः। लृटि मुमूर्षिष्यति मुमूर्षिष्यतः मुमूर्षिष्यन्ति मुमूर्षिष्यसि मुमूर्षिष्यथः मुमूर्षिष्यथ मुमूर्षिष्यामि मुमूर्षिष्यावः मुमूर्षिष्यामः। ततः तत्र
लोटि मुमूर्षतु मुमूर्षतात् मुमूर्षतां मुमूर्षन्तु मुमूर्ष मुमूर्षतात् मुमूर्षतं मुमूर्षत मुमूर्षाणि मुमूर्षाव मुमूर्षाम। अग्रे च लङि अमुमूर्षत् अमुमूर्षताम् अमुमूर्षन् अमुमूर्षः अमुमूर्षतम् अमुमूर्षत अमुमूर्षम् अमुमूर्षाव अमुमूर्षाम। विधिलिङि मुमूर्षेत् मुमूर्षेतां मुमूर्षेयुः मुमूर्षेः मुमूर्षेतं मुमूर्षेत मुमूर्षेयं मुमूर्षेव मुमूर्षेम। आशीलिङि मुमूर्ष्यात् मुमूर्ष्यास्तां मुमूर्ष्यासुः मुमूर्ष्याः मुमूर्ष्यास्तं मुमूर्ष्यास्त मुमूर्ष्यासं मुमूर्ष्यास्व मुमूर्ष्यास्म। एवं खलु। तदनन्तरं लुङि अमुमूर्षीत् अमुमूर्षिष्टाम् अमुमूर्षिषुः अमुमूर्षीः अमुमूर्षिष्टम् अमुमूर्षिष्ट अमुमूर्षिषि अमुमूर्षिषम् अमुमूर्षिष्व अमुमूर्षिष्म। लृङि अमुमूर्षिष्यत् अमुमूर्षिष्यतम् अमुमूर्षिष्यत नैव अमुमूर्षिष्यत् अमुमूर्षिष्यताम् अमुमूर्षिष्यन्त अमुमूर्षिष्यः अमुमूर्षिष्यतम् अमुमूर्षिष्यत अमुमूर्षिष्यम् अमुमूर्षिष्याव अमुमूर्षिष्याम इति इमानि अत्र रूपाणि भवन्ति। अत्र ईषद् वदामि। म्रियतेर्लुङ्लिङोश्च इत्यनेन किमुच्यते? लुङ्लिङोः शीतश्च प्रकृतिभूतान् मृगस्तङ् नान्यत्र इति खलु। नाम लुङि लिङि अपि तत्र तङेव भवति, नियमार्थम् इति उच्यते तद्। पुनः शीतप्रकृतिकादपि मृगः तङेव भवति। तर्हि तत्र लटि शीतप्रकृतिकत्वं भवति खलु, अतः म्रियते इति तत्र रूपम् अस्माभिः आत्मनेपदी पठितं खलु, वा न वा? अतः तत्र पूर्ववत्सनः इति नियमं पुरस्कृत्य प्रकृते अपि आत्मनेपदत्वं स्यात् खलु। कथं तर्हि मुमूर्षति इति प्रयोगः मूले कृतः दृश्यते? मुमूर्षते इति पूर्ववत्सनः इति पुरस्कृत्य नोच्येत वा इति चेत् अस्य विषयस्य स्पष्टता यद्यपि बालमनोरमाकारेण न कृता, तत्त्वबोधिन्यां समाधानम् अस्ति। भवन्तः तत्र पश्यन्तु। कथयति तत्र पूर्ववत्सनः इति आत्मनेपदम् इह न शङ्क्यं। तत्र कारणं कथयति। शदेः इत्यादिसूत्रद्वये सनो न इत्यनुवर्त्य वाक्यभेदेन व्याख्येयम् इति वक्ष्यमाणत्वात् इति अग्रे वक्ष्यते। प्रायः बालमनोरमाकारेण अपि अतः नोक्तम्, अग्रे वक्ष्यते इति कृत्वा। तद् अत्रत्यं वयं सूत्रक्रमं यदि पश्यामः, नाम ज्ञाषु सुदृशान्सनः नानोर्ज्ञः प्रत्याङ्ग्यां शुभः शदैः शितः म्रियतेर्लुङ्लिङोश्च तत्र कथयति। नाम शदेः व्याख्या तत्त्वबोधिनिकारं पश्यन्तु। शदेः शितः इत्यादि सूत्रद्वये शदेः शीतः म्रियतेर्लुङ्लिङोश्च इत्यत्र च एतत् सूत्रद्वये इति भावः। सनः न इत्यनुवृत्य, नाम ज्ञाषु समृद्धिशान्तनः इत्यतः सनः इति, नानोर्ज्ञः इत्यतः न इति च अनुवृत्य वाक्यभेदेन व्याख्येयम् इति वक्ष्यमाणत्वात्। पूर्ववत्सनः नाम म्रियतेर्लुङ्लिङोश्च इति सनः न भवति, शदेः शितः इत्यपि सनः न भवति इति। नैव पूर्ववत्सनः एवमेव म्रियतेर्लुङ्लिङोश्च इति यः नियमः उक्तः सः सनः विषये न भवति इति अत्र व्याख्याभेदेन, नाम वाक्यभेदेन अत्र ईषद्व्याख्या इतोपि कर्तव्या। एतादृशी व्याख्या लक्ष्यानुरोधेन एव भवति इति वक्ष्यमाणत्वात्। अग्रे कदाचित् उच्येत, अग्रे वक्ष्यते, तदा द्रक्ष्यामः। अस्तु, भवतु। अस्य विषयस्य अत्र तत्त्वबोधिनिकारेण काचित् स्पष्टता कृता। इदानीं प्रकृते अग्रे गच्छामः। आम्, तत्र बालमनोरमाकारः कथयति कूलं पिपतिषति। एवमेव अग्रिमम् उदाहरणमस्ति। कूलं पिपतिषति कोऽर्थः?
शङ्कितपतनं भवति इत्यर्थः। तनिपति इति इडपक्षे रूपम्। अस्तु अस्तु, नाम इडपक्षे अपि यत्र रूपमस्ति, इडभावपक्षे तु कश्चन विशेषः अग्रे वक्ष्यते। भवतु नाम आं, तर्हि नाम कूलं नाम पुरा नदीतः ग्रामस्य क्षेत्राणां सेचनाय तत्र कूलविशेषस्य निर्माणं कुर्वन्ति स्म। नाम जलस्य मार्गविशेषः, येन जलं गच्छति अपि च ग्रामं प्राप्नोति नदीतः अथवा सरसः। नाम तत्र शङ्का क्रियते, एतद् कूलं सम्यक् न निर्मितं, कदाचित् अस्य पतनं भवितुम् अर्हति, दार्ढ्यं न दृश्यते। पतनं नाम कदाचित् क्वचित् पर्वतप्रदेशे कूलनिर्माणं कृतं यदि, तर्हि तत्र भुवः स्खलनं जायेत इति शङ्का केनचित् क्रियते कूलं दृष्ट्वा। अथवा तत्र प्रकारान्तरेणापि कथञ्चित् पतनं तत्र सङ्गमयितुं शक्यते। पतनं नाम तत्र जलस्य अधिकः अपेक्षातः अधिकः प्रवाहः जायमानः अस्ति, अतः अस्य मध्यभागात् विनाशः भविष्यति, जलम् इतस्ततः गमिष्यति इति एतादृशः अपि अत्र अर्थः गृहीतुं शक्यः पतनस्य। तत्र आशङ्का गम्यमाना अस्ति इति कृत्वा आशङ्काविषयकक्रियावृत्तिः धातुः अत्र पत इति जायते, अतः अत्र यः सन् सः स्वार्थे भवति। नाम आशङ्कोपेते गत्यर्थके अत्र पत् धातुः यः स्वीक्रियते, तस्मात् आशङ्कायामेव, नाम तादृश आशङ्कोपेते स्वार्थे अत्र सन् प्रत्ययः भवति इति अर्थः। एवं खलु? तर्हि पिपतिषति कथयति, तनिपति इति इट्पक्षे रूपं। पूर्वं वार्तिकस्यापि विषयः अयं पठ्यमानः एव अस्ति खलु। तनिपति दरिद्रातिभ्यः सनो वा इड्वाच्यः, एवं खलु। अतः अत्र तत्र पतलु गत्यर्थकः धातुः पतति पततः पतन्ति इत्यादीनि रूपाणि भुवादौ अस्माभिः पठितान्येव सन्ति। तत्र पत् स इट् पत इस पतपत इस पपत इस पिपत इस षत्वं पिपतिषा लटि परस्मै एवं परस्मैपदरूपाणि एव भवन्ति पूर्ववत्सनः इति कृत्वा। अतः प्रकृते लटि रूपाणि भवन्ति। पिपतिषति पिपतिषतः पिपतिषन्ति, पिपतिषसि पिपतिषत्थः पिपतिषथः, पिपतिषामि पिपतिषावः पिपतिषामः। समीचीनं। ततः लिट्लकारः पिपतिषाञ्चकार पिपतिषाञ्चक्रतुः पिपतिषाञ्चक्रुः पिपतिषाञ्चकर्थ पिपतिषाञ्चक्रतुः पिपतिषाञ्चक्र पिपतिषाञ्चकार पिपतिषाञ्चकर पिपतिषाञ्चकृप पिपतिषाञ्चकृम। भुविलिटि पिपतिषां बभूव पिपतिषां बभूवतुः पिपतिषां बभूवुः, पिपतिषां बभूविथ पिपतिषां बभूवथुः पिपतिषां बभूव पिपतिषां बभूव पिपतिषां बभूविव पिपतिषां बभूविम। असिलिटि पिपतिषामासा पिपतिषामासतुः पिपतिषामासुः पिपतिषामासिथ पिपतिषामासथुः पिपतिषामास, पिपतिषामासा पिपतिषामासिव पिपतिषामासिम। लुटि पिपतिषा पिपतिषिता पिपतिषिता पिपतिषितारौ पिपतिषितारः पिपतिषितास्थः नैव पिपतिषितासि पिपतिषितास्थः पिपतिषितास्थ, पिपतिषितास्मि पिपतिषितास्वः पिपतिषितास्मः। लृटि पिपतिष्यति पिपतिशिष्यतः पिपतिशिष्यन्ति,
पिपति शिष्यसि पिपति शिष्यथः पिपति शिष्यथ पिपति शिष्यामि पिपति शिष्यावः पिपति शिष्यामः लोटि पिपतिषतु पिपतिशतात् पिपतिशतां पिपतिषन्तु पिपतिष पिपतिशतात् पिपतिशतं पिपतिशत पिपतिषाणि पिपतिषाव पिपतिषाम लङि अपिपतिषत् अपिपतिशताम् अपिपतिषन् अपिपतिषः अपिपतिशतम् अपिपतिशत अपिपतिषत् अपिपतिषम् अपिपतिषम् अपिपतिषाव अपिपतिषाम विधिलिङि पिपतिषेत् पिपतिषेतां पिपतिषेयुः पिपतिषेः पिपतिषेतं पिपतिषेत पिपतिषेयं पिपतिषेव पिपतिषेम आशीर्लिङि पिपतिष्यात् पिपतिष्यास्तां पिपतिष्यासुः पिपतिष्याः पिपतिष्यास्तं पिपतिष्यास्त पिपतिष्यासं पिपतिष्यास्व पिपतिष्यास्म ततः लुङि अपिपतिषीत् अपिपतिशिष्टाम् अपिपतिशिशुः अपिपतिशीः अपिपतिशिष्टम् अपिपतिशिष्ट अपिपतिशिशम् अपिपतिशिश्व अपिपतिशिश्म लृङि अपिपतिशिष्यत् अपिपतिशिष्यताम् अपिपतिशिष्यन् अपिपतिशिष्यः अपिपतिशिष्यतम् अपिपतिशिष्यत अपिपतिशिष्यम् अपिपतिशिष्याव अपिपतिशिष्याम इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे कथयति पतेः सनि इडभावपक्षे तु आह सूत्रं पठ्यते। पूर्वं कस्मिंश्चित् सन्दर्भे इदं सूत्रम् अस्माभिः स्मृतम् अधुना तु पठ्यमानम् अस्ति। व्याख्याता इङ्गितं करोति सनिमीमा साधौ सनिति मूले सनिमीमा घोरबलवशकपदपदाम च इसु इति सूत्रे त्रीणि पदानि भवन्ति। सनि इति सप्तम्यन्तमेकं पदं मीमा घोरबलवशकपदपदाम् इति द्वितीयं पदम् अचः नैव पदचतुष्टयमस्ति अस्मिन्। तृतीयं पदं भवति अचः षष्ठ्यन्तं पदं भवति षष्ठीविभक्तेः एकवचनम् इस् इति प्रथमान्तं भवति। मीश्च माश्च घुश्च रभश्च लभश्च शकश्च पतश्च पदुच मीमा घोरबलवशकपदपदः इति इतरेतरयोगद्वन्द्वः भवति। तेषां मीमा घोरबलवशकपदपदाम् एवं विग्रहः ज्ञेयः। साधौ सनि इति सूत्रार्थः कृतः खलु। येषाम् अचः इत् स्यात् साधौ सनि व्याख्याता कथयति सस्यार्धधातुके इत्यतः सीत्यनुवृत्तेरिति भावः अभ्यासलोप इति अस्तु अभ्यासलोपः अभ्यासलोपः अपि अस्यैव सूत्रार्थस्य विशेषः अस्ति। तर्हि अत्र लोपोऽभ्यासस्य इत्यनेन इति भावः एवं खलु। न अभ्यासलोपः इति अपि अस्य सूत्रस्य एव भागः वर्तते इति भावः। अतः अभ्यासलोपः च इत्यपि वक्तुं शक्यते किल। अथवा नैव अत्र लोपोऽभ्यासस्य तथा न व्याख्याता कथयति अत्र लोपो इत्यनेन इति भावः एवम् अत्र लोपोऽभ्यासस्य इत्यनेन अत्र लोपः भवति इति तेनैव सूत्रेण। यतोहि तत्र अत्र इत्यनेन किं गृहीतमासीत् सनिमीमा इत्यारभ्य यदुक्तं तत्र अभ्यासस्य लोपः स्यात् एवम् अतः तत् चतुस्सूत्र्यां प्रथममेव खलु इदं सूत्रम्। अन्यानि अस्माभिः पूर्वं पठितानि तद् प्रक्रियाक्रमानुरोधेन वा अथवा ग्रन्थक्रमानुरोधेन वा अधुना इदं सूत्रं कौमुद्यां पठ्यमानं वर्तते। एवं खलु। कथयति व्याख्याता तत्र नाम पत् इति खलु स
इडभावपक्षे इदं चर्च्यमानम् अस्ति। पत् स ततः येषाम् अचः इत् स्यात् सादौ सनि इत्युक्तं खलु। तर्हि पत् इत्यत्र पकारात् परतः यः अकारः तस्य इस् इति आदेशः। का स्थितिः जाता? प इस्त स अर्थात् पिस्त् पिसृत् स। व्याख्याता तत्र कथयति पिसृत् स इति स्थिते आह स्कोः संयोगाद्योरन्ते च मूले। एवं खलु सकारलोपः। तर्हि किम् अवशिष्टं? पित् स पित्पित् स पिपित् स पिपित् नैव एवं पित्पित् स इत्यवस्थायाम् अत्र लोपोऽभ्यासस्य ततः पूर्वमेव वस्तुतः इसादेशानन्तरमेव द्वित्वं कर्तव्यं। पिसृत् पिस्त पिस्त स पिपिस्त स तदनन्तरं तदेव अत्र अभ्यासलोपः पिस्त स इति अवशिष्यते। एवं खलु। अत्र इदं कार्यं किं स्कोः संयोगाद्योरन्ते च तस्य निमित्तानि सन्ति अतः लोपः भवति। कस्य? सकारस्य। किमवशिष्यते? पित् स पित् स इति भवति। समीचीनं। पित्सति इति रूपं दत्तमस्ति। अस्य रूपाणि वदामः। तत्र लटि पित्सति पित्सतः पित्सन्ति पित्ससि पित्सतः पित्सथा पित्सामि पित्सावः पित्सामः। लिटि पित्साञ्चकार पित्साञ्चक्रतुः पित्साञ्चक्रुः पित्साञ्चकर्थः पित्साञ्चक्रतुः पित्साञ्चक्र पित्साञ्चकार पित्साञ्चकर पित्साञ्चकृव पित्साञ्चकृम। भुवि लिटि पित्सां बभूव पित्सां बभूवतुः पित्सां बभूवुः पित्सां बभूविध पित्सां बभूवथुः पित्सां बभूव पित्सां बभूव पित्सां बभूविव पित्सां बभूविम। असिलिटि पित्सामासा पित्सामासतुः पित्सामासुः पित्सामासिथ पित्सामासथुः पित्सामासा पित्सामासा पित्सामासिव पित्सामासिम। लुटि पित्सिता पित्सितारौ पित्सितारः पित्सितासि पित्सितास्थः पित्सितास्थ पित्सितास्मि पित्सितास्वः पित्सितास्मः। लृटि पित्सिष्यति पित्सिष्यतः पित्सिष्यन्ति पित्सिष्यसि पित्सिष्यत्थः पित्सिष्यथ पित्सिष्यामि पित्सिष्यावः पित्सिष्यामः। लोटि पित्सतु पित्सतात् पित्सतां पित्सन्तु पित्स पित्सतात् पित्सतं पित्सत पित्सानि पित्साव पित्साम। लङि अपित्सत् अपित्सताम् अपित्सन् अपित्सः अपित्सतम् अपित्सत अपित्सम् अपित्साव अपित्साम। विधिलिङि पित्सेत् पित्सेतां पित्सेयुः पित्सेः पित्सेतं पित्सेत पित्सेयं पित्सेव पित्सेम। आशिलिङि पित्स्यात् पित्स्यास्तां पित्स्यासुः पित्स्याः पित्स्यास्तं पित्स्यास्त पित्स्यासं पित्स्यास्व पित्स्यास्म। लुङि अपित्सीत् अपित्सिष्टाम् अपित्सिषुः अपित्सीः अपित्सिष्टम् अपित्सिष्ट अपित्सिषम् अपित्सिष्व अपित्सिष्म। लृङि अपित्सिष्यत् अपित्सिष्यताम् अपित्सिष्यन् अपित्सिष्यः अपित्सिष्यतम् अपित्सिष्यत अपित्सिष्यम् अपित्सिष्याव अपित्सिष्याम। एवं रूपाणि भवन्ति। तृतीयः धातुः वार्तिके नाम इड्विकल्पविधायके वार्तिके दरिद्रा इति अस्ति। तद्विषये इदानीम् अग्रे कश्चन विशेषः द्रष्टव्यः। दरिद्रा दुर्गतौ इत्यस्मिन् अर्थे अदादिगणे अयं धातुः अस्माभिः पठितः आसीत्। व्याख्याता कथयति दरिद्रातेः सनि तनिपति दरिद्रा इति इड्विकल्पः इड्विकल्पम् उदाहरति। एवं खलु। तत्र दिदरिद्रिषति दिदरिद्रासति इति भवति। तत्र दरिद्रिषति इति इटः पक्षे रूपम्। एवं किल। दरिद्रा सा दरिद्रातुमिच्छति। एवं खलु। दरिद्रा सा इट् दरिद्रा इसा। एवं खलु। एकाचो द्वे प्रथमस्य
दरिद्रा दरिद्रा सा एवं खलु हलादिशेषः दरिद्रा इसा क्षन्तव्य दरिद्रा इसा अनेन हलादिशेषस्य तु अवसरः एव नास्ति यतोहि अन्ये हलः न सन्ति अस्तु सन्यतः इत्यनेन इत्थं दरिद्रा इसा आदौ लोपे इति च इत्यनेन आकारस्य लोपः भवति दिदरिदृ इसा दिदरिद्रिसा षत्वे सति दिदरिद्रिषा इति सन्नन्तः धातुः इटः पक्षे सिद्धो भवति एवं खलु अत्र रूपाणि वदामः तत्र लटि दरिद्रा नैव आं किं दिदरिद्रिषा इति खलु धातुः सिद्धः इटः पक्षे तर्हि दिदरिद्रिषति दिदरिद्रिषतः दिदरिद्रिषन्ति दिदरिद्रिषसि दिदरिद्रिषतः दिदरिद्रिषतः दिदरिद्रिषामि दिदरिद्रिषावः दिदरिद्रिषामः एवं खलु ततः लिटि दिदरिद्रिषाञ्चकार दिदरिद्रिषाञ्चक्रतुः दिदरिद्रिषाञ्चक्रुः दिदरिद्रिषाञ्चकर्थ दिदरिद्रिषाञ्चक्रतुः दिदरिद्रिषाञ्चक्र दिदरिद्रिषाञ्चकार दिदरिद्रिषाञ्चकर दिदरिद्रिषाञ्चकृम एवं चक्रुवत् दिदरिद्रिषाञ्चकृम अस्तु भुविलिटि दिदरिद्रिषां बभूव दिदरिद्रिषां बभूवतुः दिदरिद्रिषां बभूवुः दिदरिद्रिषां बभूविथ दिदरिद्रिषां बभूवथुः दिदरिद्रिषां बभूव दिदरिद्रिषां बभूव दिदरिद्रिषां बभूविव दिदरिद्रिषां बभूविम असिलिटि दिदरिद्रिषामास दिदरिद्रिषामासतुः दिदरिद्रिषामासुः दिदरिद्रिषामासिथ दिदरिद्रिषामासथुः दिदरिद्रिषामास दिदरिद्रिषामास दिदरिद्रिषामासिव दिदरिद्रिषामासिम एवं खलु लुटि दिदरिद्रिषिता दिदरिद्रिषितारौ दिदरिद्रिषितारः दिदरिद्रिषितासि दिदरिद्रिषितास्थः दिदरिद्रिषितास्था दिदरिद्रिषितासि नैव उत्तमपुरुष दिदरिद्रिषितास्मिन् दिदरिद्रिषितास्वः दिदरिद्रिषितास्मः ततः लृटिरूपाणि दिदरिद्रिशिष्यति दिदरिद्रिशिष्यतः दिदरिद्रिशिष्यथ दिदरिद्रिशिष्यामि दिदरिद्रिशिष्यावः दिदरिद्रिशिष्यामः लोटि दिदरिद्रिषतु दिदरिद्रिषतात् दिदरिद्रिषत्तां दिदरिद्रिषन्तु दिदरिद्रिष दिदरिद्रिषतात् दिदरिद्रिषतं दिदरिद्रिषत दिदरिद्रिषाणि दिदरिद्रिषाव दिदरिद्रिषाम लुङि अदिदरिद्रिषत् अदिदरिद्रिषताम् अदिदरिद्रिषन् अदिदरिद्रिषः अदिदरिद्रिषतम् अदिदरिद्रिषत अदिदरिद्रिषम् अदिदरिद्रिषाव अदिदरिद्रिषाम विधिलिङि दिदरिद्रिषेत् दिदरिद्रिषेतां दिदरिद्रिषेयुः दिदरिद्रिषेः दिदरिद्रिषेतं दिदरिद्रिषेत दिदरिद्रिषेयं दिदरिद्रिषेव दिदरिद्रिषेम आशिलिङि दिदरिद्रिष्यात् दिदरिद्रिष्यास्तां दिदरिद्रिष्यासुः दिदरिद्रिष्याः दिदरिद्रिष्यास्तं दिदरिद्रिष्यास्त दिदरिद्रिष्यासं दिदरिद्रिष्यास्व दिदरिद्रिष्यास्म लुङि अदिदरिद्रिषीत् अदिदरिद्रिशिष्टाम् अदिदरिद्रिशिशुः अदिदरिद्रिषीः अदिदरिद्रिशिष्टम् अदिदरिद्रिशिष्ट अदिदरिद्रिशिशम् अदिदरिद्रिशिष्व अदिदरिद्रिशिष्म लृङि अदिदरिद्रिशिष्यत् अदिदरिद्रिशिष्यताम् अदिदरिद्रिशिष्यन् अदिदरिद्रिशिष्यः अदिदरिद्रिशिष्यतम् अदिदरिद्रिशिष्यत अदिदरिद्रिशिष्यम् अदिदरिद्रिशिष्याव अदिदरिद्रिशिष्याम इति इमानि रूपाणि भवन्ति
इटः अभावपक्षे तु दरिद्रा सति इटपरकत्व अभावे सति आतुलोपीडि च इत्यपि न प्रवर्तते। सम्यक्। अतः अस्मिन् पक्षे दरिद्रा सा इति सन्नन्तः धातुः भवति अस्य लटि। तत्र किं दिदरिद्रासा इति धातुः खलु भवति। आं तस्य लटि दिदरिद्रासति दिदरिद्रासतः दिदरिद्रासन्ति दिदरिद्राससि दिदरिद्रासतः दिदरिद्रासतः दिदरिद्रासामि दिदरिद्रासावः दिदरिद्रासामः लिटि दिदरिद्रासाञ्चकार दिदरिद्रासाञ्चक्रतुः दिदरिद्रासाञ्चक्रुः दिदरिद्रासाञ्चकर्थ दिदरिद्रासाञ्चक्रतुः दिदरिद्रासाञ्चक्र दिदरिद्रासाञ्चकार दिदरिद्रासाञ्चक्र दिदरिद्रासाञ्चकृप दिदरिद्रासाञ्चकृम भुविलिटि दिदरिद्रासां बभूव दिदरिद्रासां बभूवतुः दिदरिद्रासां बभूवुः दिदरिद्रासां बभूविथ दिदरिद्रासां बभूवथुः दिदरिद्रासां बभूव दिदरिद्रासां बभूव दिदरिद्रासां बभूविव दिदरिद्रासां बभूविम असिलिटि दिदरिद्रासामास दिदरिद्रासामासतुः दिदरिद्रासामासुः दिदरिद्रासामासिथ दिदरिद्रासामासथुः दिदरिद्रासामास दिदरिद्रासामास दिदरिद्रासामासिव दिदरिद्रासामासिम लुटि दिदरिद्रासिता दिदरिद्रासितारौ दिदरिद्रासितारः दिदरिद्रासितासि दिदरिद्रासितास्थः दिदरिद्रासितास्थः दिदरिद्रासितास्मि दिदरिद्रासितास्वः दिदरिद्रासितास्मः लृटि दिदरिद्रासिष्यति दिदरिद्रासिष्यतः दिदरिद्रासिष्यन्ति दिदरिद्रासिष्यसि दिदरिद्रासिष्यथः दिदरिद्रासिष्यथः दिदरिद्रासिष्यामि दिदरिद्रासिष्यावः दिदरिद्रासिष्यामः लोटि दिदरिद्रासतु दिदरिद्रासतां दिदरिद्रासतु दिदरिद्रासतात् दिदरिद्रासतं दिदरिद्रासतां दिदरिद्रासन्तु दिदरिद्रासा दिदरिद्रासतात् दिदरिद्रासतं दिदरिद्रासत दिदरिद्रासानि दिदरिद्रासाव दिदरिद्रासाम ततः आत्मनेपद नैव लङि अदिदरिद्रासत् अदिदरिद्रासताम् अदिदरिद्रासन् अदिदरिद्रासः अदिदरिद्रासतम् अदिदरिद्रासत अदिदरिद्रासम् अदिदरिद्रासम् अदिदरिद्रासाव अदिदरिद्रासाम विधिलिङि दिदरिद्रासेत् दिदरिद्रासेतां दिदरिद्रासेयुः दिदरिद्रासेथाः दिदरिद्रासेथां दिदरिद्रासेध्वं दिदरिद्रासेय दिदरिद्रासेवहि दिदरिद्रासेमहि ततः आशीर्लिङि दिदरिद्रास्यात् दिदरिद्रास्यास्तां दिदरिद्रास्यासुः दिदरिद्रास्याः दिदरिद्रास्यास्तं दिदरिद्रास्यास्त दिदरिद्रास्यासं दिदरिद्रास्यास्व दिदरिद्रास्यास्म लुङि अदिदरिद्रासीत् अदिदरिद्रासिष्टाम् अदिदरिद्रासिषुः अदिदरिद्रासीः अदिदरिद्रासिष्टम् अदिदरिद्रासिष्ट अदिदरिद्रासिषम् अदिदरिद्रासिष्व अदिदरिद्रासिष्म आशीर्लिङि अदिदरिद्रासिष्यत् अदिदरिद्रासिष्यताम् अदिदरिद्रासिष्यन् अदिदरिद्रासिष्यः अदिदरिद्रासिष्यतम् अदिदरिद्रासिष्यत अदिदरिद्रासिष्यम् अदिदरिद्रासिष्याव अदिदरिद्रासिष्याम इति इमानि अत्र रूपाणि भवन्ति। अयं विशेषः तत्र तनिपतिदरिद्रादिभ्यः सनोवाय्ड्वाच्यः इति अत्र सम्पन्नः नाम धातुत्रयस्य इडविकल्पः। तत्र आशङ्का क्रियावृत्तिधातुद्वयम् उदाहरणत्वेन अत्र पठितं मृङ् अपि च कूल इति। कूल तु वार्तिके अपि अस्ति, मृङ् वार्तिकस्य विषयः नास्ति। एवमेव आशङ्काविषयं नाम
आशङ्काविषयक्रियावृत्तित्वं तत्तद्धातोः यदि सम्भवति प्रसङ्गानुरोधेन विवक्षानुरोधेन वा तर्हि स्वार्थे अपि सन् भवति इति नाम आशङ्कायां गम्यमानायाम् इति अस्माभिः तत्र द्रष्टव्यं भवेत् अथवा प्रयोगाः कर्तुं शक्याः। यद्यपि गुप्तिचिकित्भिः सन् मान्मद्मांशान्वयो दीर्घश्चाभ्यासस्य इत्यादिभ्यः सन् तत्र यः वर्तते सोऽपि स्वार्थे एव अस्ति, परन्तु तत्र आशङ्कार्थः अतिरिक्तः वर्तते इत्यपि अस्ति। अग्रे कथयति व्याख्याता डुमि इति मूले उक्तं खलु डुमिय मीय आभ्यां सन् खलु नाम तत्र इस् इति आदेशः अस्माभिः पित्सति इत्यत्र पठितः। यतः सनिमीमाघूरबलभः शकपत इति तत्र पत इति धातुः अस्ति इति कृत्वा इदानीं क्रमशः अस्मिन् सूत्रे नाम अचः इस् इति आदेशविधायकं यत् सूत्रं वर्तते तस्मिन् सूत्रे अन्ये ये धातवः परिगणिताः तेषामपि तत्र इसादेशे सति व्यवस्था उच्यमाना वर्तते। तत्र मी इति अस्ति खलु आदौ तत्र द्वयोः धात्वोः ग्रहणं शक्यम् इति व्याख्याता प्रतिपादयन् अस्ति। कथयति डुमिय प्रक्षेपणे स्वादिः स्वादिगणे पठितः मीय हिंसायां क्रियादिः मूले अस्ति खलु डुमिय मीय आभ्यां सन् इत्यर्थः। कथयति सनिमीमा इत्यत्र मी ग्रहणेन एतयोरुभयोर्ग्रहणम् इति भावः एवं खलु। अग्रे कथयति ननु मी इति दीर्घश्रवणात् डुमिय इति इत्यस्य ह्रस्वान्तस्य कथं ग्रहणम् इत्यतः कृतदीर्घस्येति। कथयति डुम्य धातोः सनि अध्यनगमान् इति कृतदीर्घस्य तथा मीय हिंसायाम् इति स्वतः सिद्धदीर्घस्य च मी रूप अविशेषात् उभयोरपि ग्रहणम् इत्यर्थः। नाम अत्र उभयोरपि ग्रहणमेव युक्त्या साध्यते। एतादृशयुक्त्याश्रयणं च लक्ष्यानुरोधेनैव खलु क्रियते वा न वा। अतः प्रकृते मी धातुद्वयमपि स्वीकृतं चेदपि ततः सनि परतः तत्र सनिमीमाघुरबलभशकपदपदामच इस् इत्यनेन उभयोः अचः स्थाने इस् इति आदेशः एवं खलु। मी एकत्र ह्रस्वः अच् अस्ति इ अपरत्र दीर्घः अच् अस्ति इ उभयोरपि स्थाने इस्। अतः म इस् मिस् इति जातं मिस् स इति जातमस्ति। सम्यक् तद् व्याख्याता कथयति सस्सीति मूले उक्तं खलु सस्यार्धधातुके इति तः सकारस्य तत्त्वं भवति। तदेव व्याख्याता कथयति उभयोः धात्वोः मीस इति स्थिते सनिमीमा इति इसादेशे द्वित्वे तत्रैव द्वित्वं मिस् स अत्र लोपोऽभ्यासस्य अभ्यासलोपः मिस् स तदा इदं किं सस्यार्धधातुः इति सस्य तकारः इत्यर्थः। तर्हि किं जायते मित्स इति जायते एवं खलु। धातुद्वयमपि ङित् वर्तते अतः उभयपदित्वं भविष्यति। अतः तदेव कथयति मित्सते इति कथयति प्रकृते ङित्वात् पूर्वत्सनः इति उभयपदित्वम् इति भावः। सम्यक् एवम् अत्र क्रियापदद्वयं सिद्धं भवति मी ग्रहणद्वारा। अस्य नाम परस्मैपदपक्षे आत्मनेपदपक्षे च यद्रूपद्वयं भवति तद्रूपद्वयं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठस्तु तावत् अत्रैव अस्माभिः उपसंह्रियते।
श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादौ सन् प्रकरणस्य अस्य अस्माकं क्रमे अयं 12 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।